धीमहि इति प्रयोगः अपाणिनीयप्रयोगः। नाम लौकिकव्याकरणे धीमहि इति रूपं न भवति, परन्तु वेदेषु धीमहि इति प्रयोगः अस्ति। तथा च धीमहि इति रूपं छन्दसि केवलं। लोके तावत् धीमहि इत्यर्थे ध्यायेम इति प्रयोगः कर्तव्यः। भगवान् वेदव्यासः अस्मिन् भागवतपुराणे मङ्गलश्लोके धीमहि इति रूपम् इति शब्दं प्रयुञ्जानः किम् अभिप्रैति अयं वेदानां सारः। भागवतपुराणं वेदसारभूतम्, अत एव वेदस्य तत्रापि गायत्रीमन्त्रस्य धीमहि इति शब्दम् अस्मिन् मङ्गलश्लोके सः निविष्टवान्। अर्थस्तु वयं ध्यायेम। कं ध्यायेम? सत्यं परं धीमहि। सत्यं ध्यायेम इति। सत्य इति भगवतः नाम। तत्र शब्दत्रयमस्ति। शब्दत्रयस्य मेलनेन सत्य इति रूपं निष्पद्यते। सत् ति या इति शब्दत्रयस्य मेलनेन सत्य इति रूपं भवति। सत् ति या इति शब्दत्रयम्। सत् इति शब्दः निर्दुष्टः इत्यर्थे अस्ति। सज्जनः असज्जनः, सद्गुणः असद्गुणः। तत्र सत् नाम साधु, सुंदरं, श्रेष्ठं, निर्दुष्टं। सत् शब्दः, सत् शब्दः साधुभावे स्यात्। तथा च सत् नाम साधुः इत्यर्थः। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते इति गीतासु। तथा च सत् नाम साधु। ति सत् ति या इति शब्दत्रयमस्ति। ति इत्यानन्द उद्दिष्टः येति ज्ञानम् उदाहृतम्। एकाक्षरकोशानुसारेण ति इत्यस्य आनन्द इत्यर्थः, या इत्यस्य ज्ञानम् इत्यर्थः। तत्र या इत्युक्ते या गति, या गतौ याति इत्यादि भवति खलु। तत्र गत्ये गत्यर्थाः ते ज्ञानार्थाः भवन्ति। गमनम् इत्युक्ते न केवलं गमनं, ज्ञानमपि गमनम्, अवगमनं। गमनं नाम ज्ञानम् इत्यर्थः अपि अस्ति, अवगतिः इत्यादि। अतः अत्र या इत्युक्ते ज्ञानम् इत्यर्थः। या गति इति धातोः रूपं तत्। ति इत्युक्ते आनन्द इत्यर्थः। सत् इत्युक्ते निर्दिष्टं, निर्दुष्टम् इत्यर्थः। तथा च सत्य नाम निर्दुष्टज्ञानानन्दरूपम्, निर्दुष्टानन्दज्ञानस्वरूपं, सच्चिदानन्दरूपम् इत्यर्थः। यतः ति नाम आनन्दः, या नाम चित्, चित् नाम ज्ञानं, सत् सत् चित् आनन्दरूपम् इति सच्चिदानन्दरूपत्वं सत्य इति शब्देन उच्यते। अतः सत्य इति भगवतः नाम। भगवतः देहः वर्तते, शरीरं वर्तते, परन्तु यदि शरीरं स्यात् तर्हि नाशोऽपि स्यात् इति शङ्का भवति। परन्तु तच्छरीरं न अस्मदादिशरीरसदृशम्। अस्मच्छरीरं तावत् पाञ्चभौतिकं। भगवतः शरीरं तु ज्ञानानन्दरूपं। सच्चिदानन्दशीर्षोऽसौ सच्चिदानन्दबाहुकः इत्यादि प्रमाणात्। तथा च ज्ञानानन्दशरीरसत्वात् सः सत्य शब्दवाच्यः। सत्यं नाम सच्चिदानन्दरूपः, सच्चिदानन्ददेहः इति सत्यशब्दस्य अर्थः। स च परः, सत्यं परं धीमहि। परः इत्युक्ते पूर्णः इत्यर्थः। यतः पृपालनपूरणयोः इति धातुना पूर्णः इति शब्दः, परः इति शब्दः निष्पद्यते। परः नाम पूर्णः, सर्वैः पूरितः, पूर्णः वर्तते। यतः अयं पूर्णः परः, अत एव अयं परः, परः नाम श्रेष्ठः इत्यपि अर्थः भवति। ये पूर्णाः भवन्ति ते पराः भवन्ति, परात्पराः भवन्ति। अयं परात्परः वर्तते, यतः अयं परः, अत एव परः नाम श्रेष्ठः। अपि च अयं परः, परः नाम भिन्नः इत्यपि अर्थः भवति। ये ते सर्वे मदीयाः ते तु पराः, ते तु परे इति वदन्ति। परः इत्युक्ते भिन्नः, पर अपर इति शब्दः अस्ति। परः भिन्नः। परमात्मा तावत् जीवात्मनः सकाशात् भिन्नः। कुत इत्येतत् अयं सच्चिदानन्दरूपः, अयं च न तादृशः वर्तते। अयं च पूर्णः, सर्वगुणपूर्णः, अयं च अल्पगुणयुक्तः वर्तते। अयं च सर्वज्ञः, अयं तावत् अल्पज्ञः वर्तते। सः सर्वशक्तः, अयं तु अल्पशक्तिः वर्तते। एवं रीत्या
यतः सः परः नाम पूर्णः, यतः सः परः नाम सर्वोत्तमः, अत एव सः परः नाम जीवस्य सकाशात् भिन्नः अपि वर्तते। तादृशं सत्यं ज्ञानानन्दतनुं परं सर्वस्मात् भिन्नं सकलगुणपूर्णम् अत एव सर्वोत्तमं तं नारायणं सत्यं परं धीमहि ध्यायेम सर्वेपि ध्यानं कुर्मः इति प्रथमं वाक्यम्। अत्र इतः परं तत्र विद्यमानानि यानि विशेषणानि तानि सर्वाणि सत्यम् इत्यस्य विशेषणानि। सत्यम् इति द्वितीयाविभक्तौ वर्तते। सत्यम् इति सत्यः सत्यौ सत्याः, हे सत्य हे सत्यौ हे सत्याः, सत्यं सत्यौ सत्यान् इति सत्यम् इति द्वितीयाविभक्ति एकवचनं। परः इति शब्दः द्वितीयाविभक्तौ परम् इति भवति। तथा च अयं सत्यः परः तं सत्यं परं वयं धीमहि। अयं सत्यः इदानीम् अस्माभिः कथं ज्ञेयः अत्र इदमपि ज्ञातव्यं। सत्यं परं धीमहि इत्यस्य मायावादसिद्धान्तानुसारेण कोऽभिप्रायः स्यात्? अयं परमात्मा एव सत्यः, अन्यत् सर्वं मिथ्या इति खलु मायावादसिद्धान्तः वर्तते। अतः तदनुसारेणापि श्रीमद्भागवतस्य अनेकानि व्याख्यानानि सन्ति। तेषु श्रीधरस्य व्याख्यानं, गोस्वामी-व्याख्यानं, अनेकानि व्याख्यानानि सन्ति। तत्र श्रीधरीयव्याख्याने एवं व्याख्यायते, अयं सत्यः नाम परमात्मा सत्यः पारमार्थिकः, यतः अयं सत्यः अतः इदं सर्वं जगत् मिथ्या इति ते व्याख्यान्ति। परन्तु सः अर्थः अत्र न विवक्ष्यते। परमात्मा सत्यः इत्युक्ते परमात्मनः सत्य इति नाम। श्रीमद्भागवते निरन्तरं भगवतः सत्य इति नाम उच्यते। उत्तरत्र यदा श्रीकृष्णः देवक्याः अष्टमे गर्भे उदरे आसीत् तदा उदरस्थं नारायणं ब्रह्मादयः देवाः आगत्य गर्भस्तुतिं कुर्वन्ति। तत्रापि सत्यौ रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यम् उत सत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः इति सत्य इति शब्देनैव तस्य स्तुतिं कुर्वन्ति। अतः सत्य इति शब्दः भगवतः एकं नाम वर्तते। परन्तु भगवतः सर्वं रूढं नाम न, तत्सर्वं यौगिकं नाम। सच्चिदानन्दस्वरूपः इत्यर्थे सत्यशब्दः भगवति प्रवर्तते। अतः सच्चिदानन्दरूपः इत्यर्थे सत्यशब्दः, न तु अयमेव सत्यः अन्यत् सर्वं मिथ्या इति तु तत्र नास्ति खलु। तथा अत्र उक्तं वा अयं सत्य एव अन्यत् सर्वं मिथ्या इति अत्र विषयः नास्ति श्लोके। अतः सच्चिदानन्दरूपं सर्वोत्तमं नारायणं ध्यायेम। एषः नारायणः कश्चन सर्वोत्तमः अस्ति इत्यत्र किं प्रमाणम् इति शङ्का भवति। यदि कश्चन देवः स्यात् तस्य ध्यानं कर्तव्यं, परन्तु सः अस्ति इत्यत्र किं प्रमाणम् इति नास्तिकः पृच्छति। देवः नास्ति, प्रपञ्चः सर्वोपि अस्माभिरेव सृष्टः वर्तते। एषा घटी अस्माभिः सृष्टा, एतन् मोबैल् अस्माभिरेव सृष्टम्, एतत् पुस्तकमपि अत्रैव प्रेस् मध्ये सृष्टमस्ति। प्रपञ्चः सर्वोपि अस्माभिः मम सृष्टिः, अत्र कश्चन देवः इति कश्चन नास्ति इति कश्चन वदेत्। अतः सत्यं परं धीमहि इति किं सत्य एव नास्ति इति शङ्का स्यात्। तत्र इदमुत्तरं जन्माद्यस्य यतः इति। जन्माद्यस्य यतः अन्वयादितरतश्च इति एतस्याः शङ्कायाः उत्तररूपेण उत्तरत्र विशेषणानि भवन्ति। सत्यं धीमहि इति उच्यते, सत्य एव नास्ति खलु, तस्मिन् किं प्रमाणम् इति शङ्कायां जन्माद्यस्य यतः तथा च अनुमानं प्रमाणं भवति। ईश्वरः अस्ति इति अवश्यम् अभ्युपगन्तव्यम्। कुत इति चेत् इदानीम् एषा घटी अत्र अस्ति, घटी अस्ति चेत् तत् पश्यामि अहम्, अत्यन्तं सुस्पष्टतया तत्र सूचिका द्वयं वर्तते, कनिष्ठसूचिका दीर्घसूचिका इति सूचिकाद्वयं वर्तते। तद्वयं निरन्तरं व्यवस्थिततया चलति। तत्र अव्यवस्था काचन नास्त्येव, कदाचन शीघ्रगमनं कदाचन विलम्बेन गमनम् इत्येवं नास्ति, व्यवस्थिततया तद् गच्छति। एतद् दृष्ट्वा अहं किं चिन्तयामि, एतस्य पृष्ठतः कश्चन विज्ञानी वर्तते इति चिन्तयामि। यदि विज्ञानी न स्यात् एतादृश जडपदार्थे एतादृशचैतन्यं कथम्?
जडपदार्थे एतादृशव्यवस्थितता कथं भवितुमर्हति? कश्चन विज्ञानी अस्ति, एवं बहु दृष्टं मया। अत्र विज्ञानी कश्चन अस्ति, तेनैव इदं निर्मितम्, अत्रापि कश्चन विज्ञानी अस्ति, तेनैव निर्मितम्, एषा लेखनी अपि इतः पूर्वं कश्चन विशिष्टज्ञानी आसीत्, सः एव एतत् निर्मितवान्। एवं रीत्या अत्र प्रपञ्चमपि यदि पश्यामः तत्रापि काचन व्यवस्थितता वर्तते। सूर्यः, चन्द्रः, अत्र यथा सूचिकाद्वयं तथा तत्र सूर्यचन्द्रौ निरन्तरं, तत्र शिशिरर्तुः भवति चेत् प्रातः 7 सूर्यस्य उदयः, यदि तत्र हेमन्त ऋतुः भवति तदा प्रातःकाले 6 सूर्यस्य उदयः, यदा तु वसन्त ऋतुः भवति तदा 6:30 सूर्यस्य उदयः। अयं यदा कदापि व्यत्यासः एव न भवति, व्यवस्थिततया तस्मिन् काले सूर्यः उदेति, सूर्यस्य अस्तमनकाले पूर्णिमायां चन्द्रः उदेति, अमायां तावत् सूर्यस्य साकमेव चन्द्रः उदेति। अयं कालं ज्ञापयतः, यथा अत्र सूचिकाद्वयं निरन्तरं कालं ज्ञापयतः, तद्वत् सूर्यचन्द्रौ निरन्तरं कालस्य विज्ञापने नियुक्तौ वर्तेते। यदि जडौ स्यात्, जडौ सूर्यः, सूर्यमण्डलं जडम्, एवं चन्द्रमण्डलं जडं, यथा अग्निमण्डलं जडः, तद्वत् जडपदार्थाः एते। जडपदार्थानाम् एतादृशी व्यवस्था। इदानीं पृथिवी, जलम्, अग्निः, वायुः, आकाशः। यः कोऽपि विज्ञानी वदति वा, अहम् आकाशं सृष्टवान्, अहं वायुं सृष्टवान्, अहं जलं सृष्टवान्। जलं सृष्टं दृष्ट्वा अत्र हैड्रोजन् 2 वर्तते, ऑक्सिजन् 1 वर्तते इति H2O इति तस्य व्यवस्थां कुर्युः। परन्तु जलस्य सृष्टिं ते किं कृतवन्तः? तथा च एतस्य सर्वस्य व्यवस्थितस्य प्रपञ्चस्य कश्चन विज्ञानी पृष्ठतः स्यादेव। जन्मादि अस्य यतः, अस्य नाम प्रमाणसिद्धस्य, अस्य नाम दृश्यमानस्य, इदं शब्दः खलु, इदं शब्दस्य षष्ठीविभक्ति एकवचनं, मकारान्तः पुल्लिङ्गः, इदं शब्दः, अयम्, इमौ, इमे, इमं, येनम्, इमौ, येनौ, इमान्, येनान्, अनेन, येनेन, आभ्यां, येभिः, अस्मि, आभ्यां, येभ्यः, अस्मात्, आभ्यां, येभ्यः, अस्य, अनयोः, येषाम्, अस्मिन्, अनयोः, येषु इति इदं शब्दः। तस्य षष्ठीविभक्तिः अस्य इति भवति। इदं शब्दः कदा प्रयुज्यते? प्रमाणप्रसिद्धे भवति। इदं पुस्तकं, तदेव तत् पुस्तकम् इत्युच्यते। यत् न दृश्यते, यच्च प्रमाणगोचरं न भवति तत् इत्युच्यते। यत् दृश्यमानं भवति, प्रमाणगोचरं भवति, तद् इदं शब्देन उच्यते। तथा च अस्य नाम दृश्यमानस्य पृथिव्यप्तेजो वायुवाकाशादेः अथवा नग नाकादीनां, नगो नाम पर्वतः, पर्वतसमुद्रादीनाम्, अस्य नाम दृश्यमानस्य प्रमाणप्रमितस्य, जन्मादि नाम उत्पत्त्यादि, यतः भवति, यस्य सकाशात् भवति, तं सत्यं परं धीमहि। यतः यस्मात् परमपुरुषात्, अस्य प्रमाणप्रमितस्य, जन्मादि उत्पत्ति स्थिति लयादि भवति, तम् इति पूरणीयः। यतः इति यच्छब्दः अस्ति खलु, यत्र यच्छब्दः अस्ति तत्र तच्छब्दस्य पूरणं कर्तव्यं। यत्र धूमः भवति तत्र अग्निः भवति। यच्छब्दः अस्ति चेत् तच्छब्दः भवेत्। यः धनवान् भवति सः सुखी भवति। यच्छब्दः अस्ति चेत् सः इति पूरणीयम्। एवं यतः अस्य जन्मादि तं परं धीमहि। यस्मात् सकाशात् इदं सर्वं सृष्टं तं परमात्मानं सत्यं परं ध्यायेम इति तम् इति पूरणीयं श्लोके। ततः जन्माद्यस्य यतः सत्यं परं धीमहि, जन्मादि अस्य यतः तं सत्यं परं धीमहि। इत्थ च जन्माद्यस्य यतः इति ब्रह्मसूत्रेषु एकं सूत्रम्। प्रथमं सूत्रं तावत् ब्रह्म अथातो ब्रह्मजिज्ञासा इति ब्रह्मणः विचारं कुर्मः इति वदति प्रथमसूत्रं। तद् ब्रह्म एव कथं ज्ञातव्यम्? इदानीं गां दर्शयितुं शक्नुमः। का गौः इति पृष्टे तस्य शृङ्गे गृहीत्वा अथवा कर्णयोः गृहीत्वा एषा गौः इति ज्ञापयितुं शक्यते। तदा किं तद् ब्रह्म इति प्रश्ने कृते इदं ब्रह्म इति एवं दर्शयितुं न शक्यते। ब्रह्मणः स्वरूपम् अव्यक्तस्वभावत्वात्
तदर्थं लक्षणमुखेन ज्ञातव्यं। किं तद् ब्रह्म इत्युक्ते जन्मादि अस्य यतः। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति तद् विजिज्ञासस्व तद्ब्रह्म इति तैत्तिरीयोपनिषदि वाक्यमस्ति। तदनुसारेण जन्मादि अस्य यतः तद्ब्रह्म इति ब्रह्मणः लक्षणं तत्र उक्तं ब्रह्मसूत्रेषु। तदेव ब्रह्मसूत्रम् अस्य भागवतपुराणस्य मङ्गलश्लोकस्य प्रथमशब्दः भवति जन्माद्यस्य यतः। कुत इति चेत् सत्यं परं धीमहि इति तत्र ब्रह्म इति उक्तम्, अत्र सत्यम् इत्युक्तं। तदेव तत्र अथातो ब्रह्मजिज्ञासा इत्यत्र ओम् इत्युक्तम्, अत्र परम् इत्युक्तं पूर्णमिति। ओम् इत्यनेन पूर्णत्वमेव उच्यते। अतः ओम् परं सत्यं धीमहि तत् कीदृशम् इति प्रश्ने तत्र जन्माद्यस्य यतः इत्युक्तम्, अत्रापि जन्माद्यस्य यतः इत्येव उच्यते। नाम जगज्जन्मादि कारणम् इत्यर्थः। जगतः जन्मादिकं यस्माद् भवति तादृशं सत्यं परं धीमहि इति एकं वाक्यं सम्पन्नम्। तर्हि परमात्मनः ज्ञानं केन भवति इति पृष्टे किमुक्तम्? अनुमानेन भवति। अनुमानं कथम्? इदं सर्वं जगत् सृष्टमस्ति, सृष्टस्य जगतः कश्चन स्रष्टा अपेक्षितः, स च स्रष्टा न अस्मदादिः भवामः, यतः अस्मदादेः तादृशस्य सागरस्य वा पर्वतस्य वा अथवा भूमि जल इत्यादीनां वा सर्जने शक्तिर्नास्ति। अतः अस्मद्व्यतिरिक्तः एकः एतस्य स्रष्टा वर्तते, स एव सत्यः, स एव परः इति परमात्मनि अनुमानं प्रमाणम् उक्तं भवति। क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् अथवा सृष्टत्वात् इत्येवं रीत्या एकः कर्ता अस्ति इति अनुमानेन जानीमः। वस्तुतः परमात्मनि अनुमानं कुतः? श्रुतिः अस्ति। वेदः वदति परमात्मनः एकोदाधारभुवानानि विश्वाः यतः प्रसूता जगतः प्रसूति तेतो येन जीवान् व्यससर्ज भूम्याम्। एतस्य सर्वस्य प्रपञ्चस्य एक एव परमात्मा स्रष्टा वर्तते इत्येवं श्रुतिः प्रमाणमस्ति। अतः अनुमानं कदा वक्तव्यं? श्रुतिः नास्ति चेत् वक्तव्यम्। यदि वेदेन न ज्ञायते तदा अनुमानम् अपेक्षितम्। क्वचित् धर्मसूक्ष्मादिकं भवति। धर्मविषये वेदः प्रमाणं भवति, परन्तु धर्मसूक्ष्म इदानीं पितृकार्ये पिण्डप्रदानादिविषयाः भवन्ति। तत्र तु यद्यपि श्रुतिः नास्ति चेत् तदा स्मृतिः प्रमाणं, स्मृतिरपि नास्ति चेत् कदाचित् अस्माभिः ऊहः क्रियते। श्रुतिस्मृत्यानुसारेण अनन्तरम् अनुमानं कर्तुं शक्यते। अत्र प्रथमम् अनुमानमुक्तं, तदनन्तरमुच्यते अन्वयात् इति। जन्माद्यस्य यतोऽन्वयात्, जन्माद्यस्य यतः अन्वयात्। न केवलम् अनुमानं प्रमाणं, श्रुतिरपि प्रमाणम् इति तस्य अर्थः। अन्वयो नाम श्रुतिः। अन्वयः अनुसृत्य अयः यस्मात् सः अन्वयः। वेदस्य अन्वय इति नाम। अयगतौ इति धातुः, अतः अयः नाम ज्ञानम्। अनुसृत्य अयः नाम भगवदनु अयः, भगवदनुसृत्य भगवद्विषयकं ज्ञानं यस्मात् भवति सः अन्वयः वेदः। वेदात् वयं सत्यं जानीमः, परमात्मानं ज्ञातुं शक्नुमः। अन्वयात् जन्मादि अस्य यतः इति नाम अयं भावः। जन्माद्यस्य यतः इत्यनेन कश्चन परमात्मा सिद्धः, कश्चन सर्जकः सृष्टः जगतः। परन्तु जगतः एक एव सर्जकः इति सृज्यते, किं निश्चीयते वा? एकं महद्भवनमस्ति, यूटिलिटी बिल्डिङ्ग् अस्ति। तादृशं महद्भवनस्य स्रष्टारं वयं न जानीमः। इदानीं वयम् आगतवन्तः, इतः 50 वर्षात् पूर्वं तद् निर्मितमस्ति। परन्तु तस्य कश्चन निर्माता वर्तते इति वयं जानीमः अनुमानेन। सर्वस्य भवनस्य कश्चन स्रष्टा भवति, एतस्यापि स्रष्टा भवति। परन्तु एक एव तस्य निर्मापकः सिद्ध्यति वा, अनेके कर्तारः सिद्ध्यन्ति वा? अनेके कर्तारः सिद्ध्यन्ति। कुतः? इदानीम् एतादृशम् अल्पं वस्तु एकेन कर्तुं शक्यते, परन्तु तादृशं महद्भवनं चेत् तत्र कश्चन इष्टिकां स्थापयति, कश्चन सिमेण्ट् स्थापयति, कश्चन अयः पिण्डम् आनयति, अयसः तत्र सरलाः तत्र आगच्छन्ति, तैः तत् भवनं निर्मीयते। अनन्तरं कश्चन सुधालेपनं करोति, वैट् वाश् सुधालेपनं करोति, अन्यः तत्र विद्युत् व्यवस्थां करोति।
एवम् अनेके तत्र कर्तारः भवन्ति खलु महति कर्मणि। एवमेव अत्र महति कर्मणि अस्मिन् भूमेः एवं जलस्य वायोः तेजसः आकाशस्य एतस्य सर्वस्य सृष्टौ एकः एव ईश्वरः न सिद्ध्यति, अनेके स्रष्टारः भवेयुः। यतः महद् यद्यत् कर्म वर्तते तत्र अनेके स्रष्टारः भवन्ति, एकः न भवति। अतः कथम् अत्र ईश्वरः एकः सर्वज्ञः सत्यः परः सिद्ध्यति इति शङ्का भवति। एतदर्थम् अन्वयाद् इत्युक्तम्। नाम अनुमानं तत्। अनुमानं नाम किम्? अन्यदनुसृत्य मानं भवति, स्वयं मानं न भवति। अनुमानम् अनुसृत्य मानमेव अनुमानम्। इदानीम् अनुमानमेव साक्षात् प्रमाणं न, श्रुत्यनुसारी यदि अत्र ऊहा क्रियते तर्हि तद् अनुमानं भवति। अतः अन्वयात् अनुसृत्य यः कर्तव्यः अनुमानस्यापि वेदमनुसृत्य अर्थः कर्तव्यः। वेदे तावत् एकोदाधारभुवानानि विश्वा एक एव अस्य समग्रस्य भुवनस्य कर्ता इत्यस्ति वेदे। एवं यतो वा इमानि भूतानि जायन्ते इत्यत्रापि यतः नाम एकस्मात् तद्विजिज्ञासस्व तद्ब्रह्म इति एकमेव ब्रह्म जगतः कर्ता इत्यस्ति। यत प्रसूता जगत प्रसूति इत्यत्र महानारायणोपनिषत्सु अपि तदेव ब्रह्म परमं कवीनामिति जगतः सृष्टिः येन भवति तदेव ब्रह्म इति तदेवर्तं तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनां तदेव सत्यम् इति तदेव सत्यशब्दवाच्यम् इति तत्रापि उक्तमस्ति। अतः जगतः स्रष्टृ यद्वर्तते तत् वेदात् ज्ञायते। अन्वयात् इति पञ्चमी विभक्तिः। अन्वयः अन्वयौ अन्वयः अन्वयात् अन्वयाभ्याम् अन्वयेभ्यः। अन्वयात् नाम वेदात् श्रुतेः सकाशात् यज्ञायते तादृशं सत्यं परं धीमहि। तथा च प्रथमतः श्रुत्या ज्ञायते, अनुमानेनापि ज्ञायते अस्य समस्तस्य जगतः कश्चन कर्ता अस्ति इति। स च एक एव इति श्रुत्या ज्ञायते, स च एकः सर्वज्ञः इत्यपि अङ्गीकर्तव्यः। इदानीम् अन्वयात् जगतः कर्ता ईश्वरः सिद्धः खलु। एवम् इतरतश्च नाम वेदात् इतरतश्च। वेदात् इतरत् नाम किं? पुराणादिकं तर्कः एवं प्रत्यक्षं नाम योगिनां प्रत्यक्षं नाम अन्वयात् इतरतः नाम श्रुतेः इतरस्मादपि। श्रुतेः इतरतः इत्युक्ते योगी प्रत्यक्षात् एवं पुराणादि पौरुषेयवचनात् तथा अनुमानात् तर्कात् येभ्यः अपि परमात्मानं ज्ञातुं शक्नुमः। तथा च परमात्मनविषये प्रमाणवचनार्थं जन्माद्यस्य यतोऽन्वयादितरतश्च इति वाक्यमस्ति। तत्रापि अन्वयादित्यस्य ओं तत्तु समन्वयादिति सूत्रमस्ति खलु। सः अर्थः अपि भवितुमर्हति। समन्वयः इत्युक्ते इदानीं वेदेन परमात्मनः ज्ञानं भवति इत्युक्तं, परन्तु वेदः सः परमात्मा कः इत्यत्र अत्यन्तं विवदते। क्वचित् वदति निशुसीदगणपते इति मन्त्रं वदति, न ऋते त्वत्क्रियते किञ्चनारे जगतः सर्वस्य कर्ता गणपतिः इति वदति। अन्यत्र हिरण्यगर्भसूक्ते हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेका आसीत् इत्यत्र हिरण्यगर्भ एव जगतः कर्ता इति वदति। अन्यत्र विष्णुसूक्ते तावत् विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजांसीति इत्यत्र विष्णुरेव जगतः कर्ता इति वदति। अन्यत्र नारायण इत्यत्र नारायणः इति वदति। अन्यत्र रुद्रसूक्ते तावत् एको रुद्रो न द्वितीयायतस्थे इति रुद्र एव जगतः कर्ता इति वदति। एवं वेदेन जगतः कर्तारं जानीमश्चेत् क्वचित् रुद्र एव इत्यस्ति रुद्रसूक्ते, क्वचित् हिरण्यगर्भ एव इत्यस्ति हिरण्यगर्भसूक्ते, क्वचित् तावत् इन्द्र एव इत्यस्ति। इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवालः इत्यत्र इन्द्र एव जगतः कर्ता इत्यस्ति। तथा च कथं निश्चयं कुर्मः इति शङ्का भवति। तत्र उत्तरम् अन्वयात्। अन्वयात् नाम समन्वयः। समन्वयात् समन्वयो नाम उपक्रम उपसंहारादि सम्यक् विज्ञाय कः कर्ता इति जानीमः इत्यर्थः। तदेव ब्रह्मसूत्रे। ब्रह्मसूत्रं नाम सर्वं समन्वयकरणार्थमेव ब्रह्मसूत्रमस्ति।
यत्र एवं विरुद्धज्ञानं भवति तत्र मेलयित्वा यथार्थज्ञानाय खलु ब्रह्मसूत्रं वर्तते। अतः अत्र समन्वयो नाम उपक्रमः एवमस्ति, उपसंहारः एवमस्ति। अतः अत्र उपक्रमे नारायणं महाज्ञेयम् इति नारायणस्य विषयः अस्ति। मध्ये एको रुद्रो न द्वितीयायः इत्यस्ति। अत्र रुद्रो नाम अयं विष्णुरेव। रुद्रं द्रावयते यस्मात् रुद्र इत्यभिधीयते। रुद्रो बहुशिरा बभ्रुः इत्यादिषु रुद्रशब्देन विष्णुः वाच्यः भवति। रुक् नाम रोगः, रोगस्य द्रावणं नाम विद्रावणं। रोगस्य विद्रावणम् इत्युक्ते वैद्यो नारायणो हरिः इत्युक्तक्रमेण अयमेव संसाररोगस्य विद्रावकः, मोक्षदाता। अतः अत्र रुद्रशब्देन नारायण एव उक्तः इत्येवं समन्वयः कर्तव्यः। एतेन समन्वयात् जानीमः सत्यं परं धीमहि। अयं सत्यो नारायणः, स एक एव जगतः कर्ता। एवं जन्माद्यस्य यतः अन्वयात् इतरतश्च सत्यं परं धीमहि। एतावता विरमामि, पुनः एकदा पुनरनुसन्धानं करोमि। मङ्गलश्लोकः सत्यं परं धीमहि इति आरभ्यते। धीमहि इति वैदिकशब्दप्रयोगः, गायत्र्यां विद्यमानः। श्रीमद्भागवतं गायत्र्याः साररूपः। गायत्री भाष्यरूपोऽसौ श्रीमद्भागवताभिधः इति गारुडपुराणे वर्तते। अतः गायत्री भाष्यरूपः अयं श्रीमद्भागवताभिधः ग्रन्थः। तदर्थं गायत्री शब्दः एव तत्र प्रयुक्तः। अपि च पुराणानां साररूपः वेदार्थपरिबृंहितः इति। वेदार्थपरिबृंहितत्वज्ञापनाय एव वेदस्य शब्दः वैदिकः अत्र प्रयुक्तः। सत्यम् इत्यस्य निर्दुष्टज्ञानानन्दस्वरूपम् इत्यर्थः। परं नाम पूर्णं, सर्वस्माद् उत्तमं, सर्वस्माद् भिन्नम् इत्यर्थः। तादृशं परमात्मानं धीमहि ध्यानं कुर्मः इत्यर्थः। तादृश परमात्मा अस्ति इत्यत्र किं प्रमाणम् इत्येतदर्थं जन्माद्यस्य यतः अन्वयात् इतरतश्च इति पदत्रयम् अथवा वाक्यत्रयं तत्र प्रवृत्तमस्ति। जन्माद्यस्य यतः इति ब्रह्मसूत्रस्य द्वितीयं सूत्रं, भगवतः लक्षणप्रतिपादकं सूत्रं। तच्च अनुमानम् अस्मासु ज्ञापयति। एतस्य समग्रस्य प्रपञ्चस्य कश्चन कर्ता स्यादेव, स च अस्य जगतः प्रमाणप्रमितस्य जन्मादि उत्पत्त्यादि यस्माद् भवति, यतः भवति, तत् सत्यं, तादृशं सत्यं परं धीमहि इति तस्य विशेषणं तद् भवति। ननु अस्य कर्ता एक एव, स च नारायण एव इति कथं जानीमः इति शङ्कायाम् अन्वयात् इति उत्तरत्र वाक्यमस्ति। अन्वयात् इत्यस्य अर्थद्वयम्। एकः अर्थः वेदात् इत्यर्थः, द्वितीयः अर्थः समन्वयात् इत्यर्थः। तथा च वेदस्य समन्वयं कृत्वा वयम् एक एव नारायणः अस्य जगतः कर्ता इति निश्चेतुं शक्नुमः इत्यर्थः। न केवलं वेदात् इतरतश्च नाम योगिप्रत्यक्षात्, अपरोक्षज्ञानिनाम् उपदेशात्, तथा पुराणप्रपञ्चात्, तथा अस्माकं तर्कादपि एक एव नारायणः अस्य जगतः कर्ता वर्तते, तं सत्यं परं धीमहि इति एतस्य अभिप्रायः। स्थगयामः। धन्यवादः। अत्यन्तं समीचीनं।